श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपते धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावाणस्य महिमा अतोऽध्यायागश्च पूरुषः आदोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्त्व उदयेत् पुरुषः आदोऽस्य एहाद्भवात् पुनः ततो विश्वं व्यखरामत् शासनानशने अभि तस्मात् विराड जायत विराजोऽधिपुरुषः स जातोऽत्यरिष्यथ पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वतः वसन्तो अस्यासीधाज्यम् ग्रीष्मयद्मः शरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समिधः कृताः देवायत्यज्ञन्दन्वानाः अभद्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वौतः संवृतं प्रसधाज्यम् अशोकस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जग्झुरे छन्दागुंसि जग्झुरे तस्मात् यजुस्तस्मान् जायत तस्मादस्माजायन्त एकेशो भयादतः गावोह जग्झुरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यततुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु का भूरूपाता उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू ततस्य यत्वैश्चः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षं शीष्णौद्यौ समवर्तत पभ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम् अकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा बिबधन यदास्थे दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः तमेवं विद्वान्नमृतह्य भवते नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानि सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्बोध पृथिवे रथाक्ष विश्वकर्मणः समवर्तथादि तस्य त्वष्टा विततद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नमृतह्य भवते अन्यः पन्था विद्यते यनाय प्रजापतिश्चर्ति गर्भेऽन्तः
अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परेर्थ्येनां वदमिच्छन्ति भेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासिन्वसे हरीश्च ते लक्ष्मीश्च पत्न्युः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्त्वस्तिरस्तु नः तस्तिर्मानुषेभ्यः ऊर्ध्वं जगादुमेषदं षण्णोऽस्तुध्यपते संचतुष्पते ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते हरिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अहो निश्चापदस्यान्तनाभ्यामुपरितिष्ठते बालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं जलाविस्थलं पत्यागोरसं निभम् अस्यान्ते सुश्रगं सर्वं प्रतिष्ठितम् महानग्निर्विश्वार्तिर्विश्वतोमुखः सोऽग्रभग्वोजन् तिष्ठन्नाहारमजरकविः तिर्यगोर्धमदस्याहीरश्मयस्तस्य सन्तता सन्धावयतु स्वं देहमापादतलमस्तकः तस्याः शिखाया मध्ये परम आत्मावस्थितः स ब्रह्म स शिव स हरीश्वेन्द्र मोक्षरः परमश्वरात् सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलं योद्धरेतं नरोभाष्यं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः सहना भवतु सहनो भुनक्तु अहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश शरणं शरणं देवा गणेश शरणं शरणं देवा
शेरा वाली माँ मेरी जोता वाली माँ
जय भवानी माँ अम्बे भवानी माँ अम्बे भवानी माँ साई भवानी माँ जय जय भवानी माँ अम्बे भवानी माँ भवानी माँ अम्बे भवानी माँ अम्बे भवानी माँ साई भवानी माँ जय जय भवानी माँ अम्बे भवानी माँ भवानी माँ अम्बे भवानी माँ शांति शांति समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।